अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। दिल्ली मदिरा नीतिगते भ्रष्टाचार प्रकरणे अरविंद केजरीवालेन अवाप्तां मुक्तिमालक्ष्य प्रवर्तन निदेशालयेन पञ्जीकृतायां याचिकायां दिल्ल्युच्चन्यायालये वादश्रवणम् अद्य भवेत्। अवर-न्यायालयेन जून मासस्य 20 दिनाङ्के केजरीवालाय मुक्तिः उद्घोषिता आसीत्। भाजपेति दलस्य दिल्ली प्रदेशस्य कार्यकर्तारः वर्धमानायाः विद्युद्भुक्तेः विरोधे अद्य कुर्युः प्रदर्शनम्। दिल्लीं समेत्य 14 जनपदेषु भाजपादलीयं प्रदर्शनम्। ऋतुविभागेन ख्यापिता कर्णाटक केरल कोङ्कण गोवा क्षेत्रेभ्यः अतिवृष्टेः रक्तवर्णीया सञ्चेतना। गोवा राज्ये अद्य सर्वविद्यालयाः पिहिताः स्युः। राष्ट्रीय राजधानी क्षेत्रे तावत् आसप्ताहम् अल्पवृष्टेः अस्ति संभावना। केपी शर्मा ओली इत्येषः अद्य नेपाल प्रधानमन्त्रीरूपेण पदस्य शपथं स्वीकुर्यात्। चतुर्थवारं दायित्वम् असौ प्रधानमन्त्रीपदस्य सम्भालयेत्। राष्ट्रपतिः पौडेल इत्यसौ कारयेत् पदस्य गोपनीयतायाः च शपथम्। यूरोकप इत्याख्या पदकन्दुकक्रीडायाः प्रथिता प्रतियोगिता स्पेन् दलेन विजिता। रोमाञ्चके निर्णायके द्वन्द्वे इंग्लैण्ड् दलं 2-1 इति गोलाङ्कान्तरालेन पराजित्य चतुर्थवारं यूरोकप इत्याख्य प्रतियोगिता विजेतृ जातं स्पेन् दलम्। स्पेन् देशस्य कार्लोस अल्काराज इत्यसौ अनारतं द्वितीयवारं जितवान् विम्बल्डन् प्रतियोगिताम्। अन्तिमे निर्णायके च द्वन्द्वे नोवाक जोकोविच इत्येतं 3 क्रमेषु प्रभाविरूपेण पराजितवान् असौ। अल्काराज इत्येतेन तावत् आहत्य आप्तः चतुर्थः मुख्य प्रतियोगिताजयः। अधुना वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी रविवासरे सामाजिकान्तर्जालफलके एक्स इत्यत्र उत्कृष्टाम् उपलब्धिं समार्जयत्। तत्र प्रधानमन्त्रिणः 10 कोटिसङ्ख्याकाः अनुसर्तारः जाताः। प्रधानमन्त्री मोदी एक्स इत्यत्र अनुसर्तृसङ्ख्याधारेण जगति सर्वतः अग्रस्थः वैश्विकनेता अस्ति। वस्तुतः लोकप्रियता प्रकरणे प्रधानमन्त्रिणः प्रभावः न केवलम् एक्स इत्यत्र एव अपितु अन्येषु अपि सामाजिकान्तर्जालफलकेषु प्रभूतसङ्ख्यायाम् अस्ति इति। उत्तरप्रदेशे भाजपेति दलस्य कार्यसमित्या राजनीतिकः एकः प्रस्तावः अभिस्वीकृतः। एतस्मिन् प्रस्तावे जनकल्याणाय प्रधानमन्त्रिणे नरेन्द्रमोदिने उत्तरप्रदेशमुख्यमन्त्रिणे च धन्यवादः प्रदत्तः अस्ति। राजनीतिके प्रस्तावे एकस्मिन् हस्ते संविधानम् अपरस्मिन् च हस्ते समताचिह्नं स्वीकृत्य समाजसम्मुखम् आगन्तुं जनानाम् आवाहनं कृतम्। एतदतिरिच्य छत्रपति शिवाजी महाराजम् अथ महात्मा ज्योतिबा फुले वर्यं पथप्रदर्शकं मत्वा दलस्य अग्रगमनं संकल्पितम् उद्घोषितञ्च। एतस्मिन् प्रस्तावे सपा कांग्रेस दले विरुध्य आक्षेपः कृतः। प्रस्तावे राहुल गान्धिः हिन्दूविरोधी संसूचितः अस्ति। सहैव तत्रोल्लेखः अस्ति यदि प्रशासने राहुल गान्धी इत्यस्य विजयः अभविष्यत् तर्हि हिन्दू इति शब्दस्य उच्चारणे अपि प्रतिबन्धः अभविष्यत्। ओडिशा राज्ये स्थितायां पुरीनगर्यां भगवतः श्रीजगन्नाथमन्दिरस्य प्रतिष्ठितः रत्नभण्डार इति अमूल्यनिधिप्रकोष्ठः गतदिने उद्घाटितं गतः। इतः पूर्वं 46 वर्षाणां पूर्वम् अर्थात् 8सप्तत्यधिक-1900 जुलै मासस्य 14 दिनाङ्के अयं प्रकोष्ठः उद्घाटितः आसीत्। राज्यप्रशासनेन संघटितया 16 सदस्यीयया उच्चस्तरीयसमित्या रत्नभण्डारगृहस्य निरीक्षणार्थं तत्र स्थितानाम् आभूषणानाम् अमूल्यवस्तूनां च लेखादिविवरणार्थं परामृष्टमासीत्।
पूर्णप्रक्रिया सर्वथा दोषरहिता स्यात्। एतदर्थं मन्दिरसञ्चालनगणेन सह रिजर्व बैंक इत्यस्य अथ भारतीयपुरातत्त्वसर्वेक्षणस्य प्रतिनिधयः अपि तत्र उपस्थिताः आसन्। रत्नभण्डारगृहे विद्यमानानां वस्तूनाम् आङ्किकीयं विवरणं तत्र क्रियमाणमस्ति। दिल्ली विश्वविद्यालयस्य उत्तरपरिसरस्थिते विश्वविद्यालय छात्रसङ्घकार्यालये कांग्रेस दलस्य NSUI इति छात्रदलेन उत्पातः कृतः। गतप्रातः प्रायः 3 वादने एषा घटना जाता। तत्र दिल्ली विश्वविद्यालय छात्रसङ्घस्य उपाध्यक्षम् अभिदहिया इत्येतं यश नान्दल, रौनक खत्री, सिद्धार्थ शौरान इत्येतान् च समेत्य प्रायः 40 NSUI इत्यस्य कार्यकर्तारः छात्रसङ्घाध्यक्षस्य तुषार ढेडा इत्यस्य, सचिवस्य अपराजितायाः सह सचिवस्य सचिन बैसला इत्यस्य च कार्यालयान् अथ अतिथिकक्षं च नष्टीकृतवन्तः। एतस्मिन् उत्पाते छात्रसङ्घाध्यक्षस्य तुषारस्य कार्यालये स्थिता भगवतः श्रीरामस्य प्रतिमा अपि नष्टा अभवत्। कार्यालयपरिसरस्य अतिथिगृहे स्थापितं जलशीतकं, कार्यालयस्य मुद्रणयन्त्रम्, अन्यानि च वस्तूनि NSUI कार्यकर्तृभिः नष्टीकृतानि। तत्र प्रत्यक्षदर्शी सुरक्षाकर्मी संसूचितवान् यत् कार्यालये घटनायाः पूर्वम् उपस्थिताः ते जनाः छात्रसङ्घकार्यालयस्य परिसरे एव उपाध्यक्षस्य कक्षे मद्यपानं कृतवन्तः आसन्। अखिल भारतीया विद्यार्थी परिषद एतस्य घटनाक्रमस्य भृशं निन्दनम् अकरोत्। अथ दिल्ली विश्वविद्यालयीयं प्रशासनं दिल्ल्यारक्षिबलञ्च घटनाक्रमे सम्मिलितानि अपराधिकतत्त्वानि विरुध्य कठोरकार्याचरणाय न्यवेदयत्। सहैव उपाध्यक्षम् अभिदहिया इत्येतं त्वरितम् एव पदात् अपसारणाय अपि अपृच्छत्। संयुक्तराज्यामेरिकादेशस्य पूर्वराष्ट्रपतौ डोनाल्ड ट्रम्प इत्यस्मिन् जाते आक्रमणे FBI इत्येषा संस्था निरीक्षते। एतस्मिन् प्रकरणे FBI इति संस्थया उक्तं यत् आक्रमणकर्ता थॉमस मैथ्यू क्रूक्स इति नामधेयः 20-वर्षीयः आसीत्। असौ आक्रमणकर्ता पेन्सिल्वेनिया राज्यस्य बेथेल पार्क इत्यस्य निवासी आसीत्। FBI इति संस्थया कथितं यत् एतस्मिन् प्रकरणे अन्वीक्षणम् इतोपि प्रवर्तमानमस्ति। एतेन सहैव संस्थया अन्वीक्षणे सहयोगार्थं लोकाः अपि निवेदिताः सन्ति। संस्थया आग्रहः कृतः यदि एतत् सम्बद्धं किमपि चित्रं, चलचित्रं वा यदि कस्यापि समीपे भवेत् तर्हि ते अवश्यम् अन्तर्जालद्वारा प्रेषयेयुः इति। प्राणहरणपरम् आक्रमणं सम्मुखीकृत्य अथ चिकित्सालयात् सर्वतः स्वस्थः इत्येतं परामर्शं च अङ्गीकृत्य ट्रम्प इत्येषः नैजं निर्वाचनप्रचाराभियानं सततं सञ्चालयितुं निर्णीतवान्। चिकित्सालयात् अवकाशे प्राप्ते सति ट्रम्प इत्येषः स्वविमानेन विलम्बरात्रौ नेवार्क लिबर्टी इति अन्ताराष्ट्रियं विमानपत्तनं प्राप्नोत्। संयुक्तराज्यामेरिकायाः पूर्वराष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः संयुक्तराज्यामेरिकादेशस्य गुप्तसुरक्षाधिकारिभिः आयुधधारिभिः सह दृष्टिं गतः आसीत्। संयुक्तराज्यामेरिकादेशस्य पूर्वराष्ट्रपतिं डोनाल्ड ट्रम्प इत्येतम् उद्दिश्य जाते प्राणघातकाक्रमणविषये प्रधानमन्त्री नरेन्द्र मोदी चिन्ताम् अभिव्यक्तवान्। प्रधानमन्त्री नरेन्द्र मोदी सामाजिकान्तर्जालपटले X इत्यत्र लिखितवान् यत् मम मित्रं पूर्वराष्ट्रपतिं डोनाल्ड ट्रम्प इत्येतम् आलक्ष्य जातेन आक्रमणेन अहम् अतीव चिन्तितः अस्मि। एतस्याः घटनायाः अहं घोरनिन्दां करोमि। राजनीत्यां लोकतन्त्रे च हिंसायाः कृते कथमपि स्थानं नास्ति। तस्य शीघ्रं स्वस्थतां कामये। अस्माकं समवेदनाः प्रार्थनाः च मृतानां व्रणितानां संयुक्तराज्यामेरिकीयानां जनानां परिवारसदस्यैः सह सन्ति। ऋतुविभागेन कर्णाटक केरल कोङ्कण गोवा क्षेत्रेभ्यः अतिवृष्टेः रक्तवर्णीया सञ्चेतना ख्यापिता अस्ति। गोवाराज्ये अद्य सर्वविद्यालयाः तत्र पिहिताः स्युः। राष्ट्रियराजधानीक्षेत्रे तावत् आसप्ताहम् अल्पवृष्टेः सम्भावना अपि तत्र ऋतुविज्ञानविभागेन ख्यापिता अस्ति।
अपरत्र बिहारराज्ये जलप्लवदुस्थितिः अनारतं विकराला एव। प्रबलवृष्ट्या अथ नेपालतः कोसी जलबन्धे 1,02 क्यूसेक् मित जलराशेः निस्तारणकारणाच्च बिहारस्य अनेके जनपदाः जलप्लवदुस्थित्यां सन्ति। कोसी, कमलाबलान्, गण्डक, परमान प्रभृति नदीनां जलस्तरे अकस्मात् जातया प्रवृद्धया अनेके ग्रामाः तत्रत्याः जलमग्नाः सन्ति। क्षतिस्तरं समाकलयत् स्थानीयप्रशासनेन सह राष्ट्रियापत्प्रतीकारबलीयं दलं निरन्तरं साहाय्यसमुद्धारकार्येषु संलग्नमस्ति। नागरिकाञ्च सर्वान् सुरक्षितस्थानानि यावत् प्रापयितुं प्रशासनं सम्पूर्णतः उच्चसञ्चेतनास्थित्यामस्ति। एतन्मध्ये ऋतुविज्ञानविभागेन राज्यस्य कैमूर, बक्सर, गोपालगंज, सीवान, सारण, किशनगंज, भोजपुर, पूर्णिया, कटिहार, अररिया जनपदेषु प्रबलवृष्टेः वज्रपातस्य सम्भावनापि ख्यापिता आसीत्। भारतस्य जिम्बाब्वे देशस्य च दलयोः मिथः पञ्चस्पर्धा समन्वितायाः क्रिकेट् क्रीडायाः 20-20 शृङ्खलायाः पञ्चम्यां हि स्पर्धायां ह्यः हरारे क्रीडाङ्गणे भारतीयदलेन जिम्बाब्वे दलं 42 धावनाङ्कैः पराजितम्। तावत्पूर्वं क्रीडता भारतीयदलेन 67 धावनाङ्काः समर्जिताः आसन्। भारतार्थं सञ्जू सैम्सन् इत्यसौ सर्वाधिकान् 58 धावनाङ्कान् समर्जितवान्। ततः जिम्बाब्वे दलम् 68 धावनाङ्कपरं लक्ष्यम् अनुसरत् केवलान् 25 धावनाङ्कान् एव समर्जितुं समर्थम् अभवत्। तीव्रतरान् 26 धावनाङ्कान् अथ स्तोभद्वयं समर्ज्य तावत् शिवम दुबे इत्यसौ स्पर्धापुरुषः अथ वाशिङ्ग्टन् सुन्दरः प्रतियोगितापुरुषः चितौ जातौ। तावत् पञ्चस्पर्धा समन्वितायां क्रिकेट् क्रीडायाः 20-20 शृङ्खलायां हि एतस्यां भारतीयदलेन 4-1 इत्यन्तरालेन प्रबलः जयः समर्जितः। टेनिस् क्रीडायाः प्रथितायाः विम्बल्डन् प्रतियोगितायाः पुरुषैकलवर्गीये निर्णायके द्वन्द्वे नोवाक् जोकोविच्, कार्लोस् अल्कराज़ इत्येतौ मध्ये संघट्टः जातः। तावत् जोकोविच् इत्येतम् अनारतं 3 क्रमेषु पराजित्य ह्यः कार्लोस् अल्कराज़ इत्येतेन चतुर्थः मुख्यप्रतियोगिताजयः आप्तः। अपरत्र परह्यः एव चेक् गणराज्यस्य बार्बोरा क्रजिकोवा इत्यसौ टेनिस् क्रीडायाः विम्बल्डन् प्रतियोगितायाः महलैकलवर्गीयं जेतृत्वम् अर्जितवती। अन्तिमे निर्णायके च संघट्टे क्रेजिकोवा इत्यसौ इटली देशस्य जेस्मिन् पाउलिनी इत्येतां ससङ्घर्षं पराजेतुं सफला अभवत्। एकलक्रीडायां क्रेजिकोवा इत्येतस्याः द्वितीयः मुख्यप्रतियोगितापरः जयः अस्ति। इतः पूर्वं 21-2000 वर्षे तया फ्रेंच ओपन इत्याख्या टेनिस् क्रीडायाः मुख्या प्रतियोगिता जिता आसीत्। ऐषमः यूरो कप इत्येतस्याः पदकन्दुकक्रीडाप्रतियोगितायाः निर्णायके द्वन्द्वे स्पेन् इंग्लैंड इत्येतयोः दलयोः मध्ये जाते संघट्टे स्पेन् दलेन विजयः अधिगतः। इंग्लैंड दलं तावत् एतस्मिन् संघट्टे विजयं प्राप्य 58 वर्षीयाम् उपाधिविरहितां दूरीकर्तुं प्रयासं कृतवत्। गतायां यूरो कप इत्येतस्यां प्रतियोगितायां निर्णायके द्वन्द्वे इंग्लैंड दलम् इटली देशविरुद्धं पराजितं जातमासीत्। पुनरपि दलमेतत् पराजितम् एव जातं। तावत् स्पेन् दलं चतुर्थवारं यूरो कप इत्येतां प्रतियोगितां जेतुं सफलम् अभवत्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्। भाई यहाँ बैठ के बातें क्यों करते हो तुम लोग?